नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। इससे पूर्व पाठ में हमने शानच प्रत्यांत रूप के बारे में जानकारी ली थी। इस पाठ में हम उसी विषय का अनुवर्तन करेंगे। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं शत्रुप्रत्यय विषये ज्ञातवन्तः। शत्रुप्रत्ययः परस्मैपदिभ्यः भवति, तथैव आत्मनेपदिभ्यः शानच् प्रत्ययः भवति। बालकः वर्धमानः अस्ति। वर्धमानः इति अत्र शानजन्तं पदम्। एवमेव बहूनि वाक्यानि वयं जानीमः। यथा वृक्षस्य पर्णं कम्पमानम् अस्ति। बालकः आन्दोलिकायां मोदमानः अस्ति। बालिका कटे विराजमाना अस्ति। अध्यक्षः वेदिकातः भाषमाणः अस्ति। इत्यादीनि वाक्यानि भवन्तः भवत्यः जानन्त्येव। एतादृशानि वाक्यानि इदानीं भवतीषु एकैका अपि वदति। भवती वदतु। चोरः पलायमानः अस्ति। वेदिकातः सः भाषमाणः अस्ति। आकाशे नक्षत्रं शोभमानम् अस्ति। सः स्मयमानः अस्ति। उत्तमम्। सा लज्जमाना उपविशति। सूर्यः आकाशे प्रकाशमानः अस्ति। लतायां पुष्पं विराजमानम् अस्ति। सा वर्धमाना अस्ति। उत्तमम्। शिशुः वर्धमानः अस्ति। भिक्षुकः भिक्षां याचमानः अस्ति। रमेशः परीक्षमाणः अस्ति। सः आकाशं वीक्षमाणः अस्ति। शानजन्तरूपं विशेषणं भवति। तत्कारणतः विशेषणविशेष्यभावस्य नियमस्य अन्वयनं भवति। यदि विशेष्यं पुल्लिङ्गं भवति तर्हि विशेषणमपि पुल्लिङ्गं भवति। तर्हि इदानीं प्रथमा पङ्क्तिः विशेष्यं विशेषणञ्च उभयमपि पुल्लिङ्गं भवेत्। तादृशं वाक्यं वदति। वदतु। आरक्षकं दृष्ट्वा चोरः पलायमानः अस्ति। सः तेन वस्त्रेण शोभमानः अस्ति। हारः कण्ठे शोभमानः अस्ति। वृक्षः उद्याने वर्धमानः अस्ति। समीचीनम्। इदानीं द्वितीया पङ्क्तिः स्त्रीलिङ्गशब्दं वदति। समस्या वर्धमाना अस्ति। एषा ज्ञानं प्राप्तुं यतमाना अस्ति। सा कष्टं सहमाना अस्ति। लता वेपमाना अस्ति। उत्तमम्। इदानीं तृतीया पङ्क्तिः वदति यत्र विशेषणं विशेष्यम् उभयमपि नपुंसकलिङ्गं भवति। वदतु। फलं लतायां वर्धमानम् अस्ति। एतेषु पुरुषेषु तस्य मुखं शोभमानम् अस्ति। तस्याः शरीरं कम्पमानम् अस्ति। मित्रं स्मयमानम् अस्ति। शानजन्तरूपं विशेषणं भवति इति कारणतः विशेष्यस्य लिङ्गानुगुणं तस्य रूपं भवति इति ज्ञातवन्तः। एवमेव विशेष्यस्य वचनमपि शानजन्तरूपम् अनुसरति। एतद्विषये कानिचन उदाहरणानि लिखामि।
अत्र त्रीणि वाक्यानि सन्ति। बालकः वन्दमानः अस्ति, बालकौ वन्दमानौ स्तः, बालकाः वन्दमानाः सन्ति। एतेषु त्रिषु वाक्येषु वन्दमानः, वन्दमानौ, वन्दमानाः इति शानजन्तरूपाणि। शानजन्तरूपाणि विशेषणानि। तर्हि एतेषु वाक्येषु क्रमशः पश्यामः। बालकः विशेष्यमस्ति, एकवचने अस्ति। बालकौ अत्र द्वितीयवाक्ये विशेष्यं, वचनं द्विवचनं। बालकाः वन्दमानाः सन्ति इत्यत्र बालकाः इति विशेष्यं बहुवचनम्। एतत् कारणतः वन्दमानाः इति विशेषणमपि बहुवचने अस्ति। प्रथमवाक्ये बालकः एकवचनं, तत् कारणतः वन्दमानः इति शानजन्तरूपम् एकवचने अस्ति। बालकः वन्दमानः अस्ति। द्वितीयवाक्ये बालकौ द्विवचनं, तत् कारणतः शानजन्तरूपं वन्दमानौ इति द्विवचने अस्ति। बालकौ वन्दमानौ स्तः, बालकाः वन्दमानाः, बालकाः इति बहुवचने, तत् कारणतः विशेष्यम् अनुसरति। वन्दमानाः इति शानजन्तरूपं, तत् कारणतः वन्दमानाः इति बहुवचने रूपम् अस्ति। बालकाः वन्दमानाः, एवं बालकः वन्दमानः अस्ति, बालकौ वन्दमानौ स्तः, बालकाः वन्दमानाः सन्ति। एतेषु वाक्येषु शानजन्तस्य एकवचनरूपं, द्विवचनरूपं, बहुवचनरूपं च प्रयुक्तमस्ति। एवमेव विविधानां धातूनाम् अभ्यासं कुर्मः। अहम् एकं शानजन्तरूपं वदामि, भवन्तः तदपि उक्त्वा अन्यानि अपि रूपाणि वदन्ति। यथा अहं शोभमानः इति वदामि, भवत्यः शोभमानः, शोभमानौ, शोभमानाः एवं वदन्तु। लज्जमानः, लज्जमानः, लज्जमानौ, लज्जमानाः। कम्पमानः, कम्पमानः, कम्पमानौ, कम्पमानाः। वर्धमानः, वर्धमानः, वर्धमानौ, वर्धमानाः। डयमानः, डयमानः, डयमानौ, डयमानाः। म्रियमाणः, म्रियमाणः, म्रियमाणौ, म्रियमाणाः। भाषमाणः, भाषमाणः, भाषमाणौ, भाषमाणाः। कासमानः, कासमानः, कासमानौ, कासमानाः। भासमानः, भासमानः, भासमानौ, भासमानाः। द्योतमानः, द्योतमानः, द्योतमानौ, द्योतमानाः। जायमानः, जायमानः, जायमानौ, जायमानाः। समीचीनम्। इदानीं भवत्यः एकवचनरूपं, द्विवचनरूपं, बहुवचनरूपं च ज्ञातवत्यः। इदानीम् एतादृशानि त्रीणि अपि वाक्यानि भवत्यः वदन्ति वा? अस्तु, वदामः। भवती वदतु। पक्षी डयमानः अस्ति, पक्षिणौ डयमानौ स्तः, पक्षिणः डयमानाः सन्ति। वृक्षः एधमानः अस्ति, वृक्षौ एधमानौ स्तः, वृक्षाः एधमानाः सन्ति। निर्धनः कामयमानः अस्ति, निर्धनौ कामयमानौ स्तः, निर्धनाः कामयमानाः सन्ति। भिक्षुकः याचमानः अस्ति, भिक्षुकौ याचमानौ स्तः, भिक्षुकाः याचमानाः सन्ति। शानजंत रूप विशेषण बनता है, वह विशेष्य के वचन का अनुसरण भी करता है। इसके उदाहरण भी आपने देखे। इदानीं स्त्रीलिंगरूपाणि एवं भवन्ति। यथा वर्धमाना, वर्धमाने,
वर्धमानाः वन्दमाना वन्दमाने वन्दमानाः शोभमाना शोभमाने शोभमानाः इदानीं स्त्रीलिङ्गरूपाणि उपयुज्य भवत्यः वाक्यानि वदन्तु। भवती वदतु। नौका प्लवमाना अस्ति। नौके प्लवमाने स्तः। नौकाः प्लवमानाः सन्ति। दुष्टा पलायमाना अस्ति। दुष्टे पलायमाने स्तः। दुष्टाः पलायमानाः सन्ति। पुनः वदतु। दुष्टा पलायमाना अस्ति। दुष्टे पलायमाने स्तः। दुष्टाः पलायमानाः सन्ति। शिक्षिका परीक्षमाणा अस्ति। शिक्षिके परीक्षमाणे स्तः। शिक्षिकाः परीक्षमाणाः सन्ति। बालिका ऊहमाना अस्ति। बालिके ऊहमाने स्तः। बालिकाः ऊहमानाः सन्ति। नपुंसकलिङ्गरूपाणाम् अभ्यासं कुर्मः। नपुंसकलिङ्गरूपाणि एवं भवन्ति। वर्धमानं वर्धमाने वर्धमानानि वन्दमानं वन्दमाने वन्दमानानि शोभमानं शोभमाने शोभमानानि। इदानीम् एतानि रूपाणि उपयुज्य वाक्यानि वदन्तु। भवती वदतु। मित्रं स्मयमानम् अस्ति। मित्रे स्मयमाने स्तः। मित्राणि स्मयमानानि सन्ति। मुखं शोभमानम् अस्ति। मुखे शोभमाने स्तः। मुखानि शोभमानानि सन्ति। वृक्षे फलं वर्धमानम् अस्ति। वृक्षे फले वर्धमाने स्तः। वृक्षे फलानि वर्धमानानि सन्ति। आकाशे नक्षत्रं शोभमानम् अस्ति। आकाशे नक्षत्रे शोभमाने स्तः। आकाशे नक्षत्राणि शोभमानानि सन्ति। उत्तमम्। भवत्यः त्रिषु अपि वचनेषु वाक्यानि समीचीनतया उक्तवत्यः। शानजन्त का पुल्लिंग, स्त्रीलिंग और नपुंसक लिंग में एक वचन, द्विवचन, बहुवचन के रूपों में अभी तक आपने अभ्यास किया। शानजन्त रूपं विशेषणम् इति स्मरन्त्येव। विशेषण विशेष्य भावस्य नियममपि स्मरन्ति। विशेष्यस्य विभक्तिमपि विशेषणम् अनुसरति। एतद्विषये इदानीम् अवलोकनं कुर्मः। कानिचन वाक्यानि लिखामि, अनन्तरं विश्लेषणं कुर्मः। प्रथमवाक्यं बालकः वन्दमानः अस्ति। वन्दमानं बालकं पश्यामि। वन्दमानेन बालकेन सह सम्भाषणं करोमि। प्रथमवाक्ये शानजन्तरूपं प्रथमाविभक्त्यन्तम् अस्ति। द्वितीयवाक्ये द्वितीयान्तम् अस्ति। तृतीयवाक्ये तृतीयाविभक्त्यन्तम् अस्ति। एवमेव सर्वासु अपि विभक्तिषु रूपाणि भवन्ति। एतादृशानां वाक्यानाम् अभ्यासं कुर्मः।
वर्धमानं शिशुं माता उन्नयति। जायमानां समस्याम् अहं निवारयामि। द्योतमानं दृश्यम् अहं पश्यामि। मोदमानेन मित्रेण सह सम्भाषणं करोमि। उत्तमम्। सेवमानेन सेवकेन सह यजमानः भाषते। खिद्यमानां सखीं सान्त्वयामि। याचमानाय भिक्षुकाय माता भिक्षां ददाति। प्रार्थयमानाय भक्ताय देवः वरं ददाति। विशेष्यस्य विभक्तिं शानजन्तरूपम् अनुसरति इति भवत्यः सम्यक् ज्ञातवत्यः। यह आप जानते ही हैं कि विशेषण विशेष्य की विभक्ति का अनुसरण करता है। शानजंत भी विशेष्य के वचन का अनुसरण करता है। इसके उदाहरण भी आपने अब तक देखे। केषाञ्चित् धातूनां शानजन्तरूपाणि विशिष्टानि भवन्ति। यथा अधीते अधीयानः, भुङ्क्ते भुञ्जानः, मनुते मन्वानः, कुरुते कुर्वाणः। एतेषां प्रयोगे जागरूकता अपेक्षिता भवति। शयान, अधियान आदि रूपों में थोड़ा सा परिवर्तन होता है, यह भी आप जान गए होंगे। कराविव शरीरस्य कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते तन्मित्रं मित्रमुच्यते कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते तन्मित्रं मित्रमुच्यते। इदानीं सुभाषितस्य अर्थं वदामि। एतस्मिन् सुभाषिते मित्रस्य लक्षणं वर्णितम् अस्ति। शरीरस्य अंगरूपेण हस्तौ स्तः। शरीरस्य यदा आपद् भवति तदा हस्तौ साहाय्यं कुरुतः। एवमेव अस्माकं शरीरस्य मुख्यभूते अंगे नेत्रे नेत्रयोः पक्ष्मणि स्तः। यदा नेत्रस्य आपदागच्छति तदा पक्ष्मणि रक्षणं कुरुतः। यथा हस्तौ पक्ष्मणि रक्षणं कुर्वन्ति तथैव अविचिन्त्य एव मित्रम् आपदि रक्षणं करोति चेत् तदेव सन्मित्रम्। इस सुभाषित का अर्थ इस प्रकार है। शरीर के किसी भाग में यदि कोई कष्ट होता है तो हाथ उसकी सहायता के लिए तत्पर रहते हैं। वैसे ही आंखों में अगर कोई कष्ट होता है तो पलकें उसकी रक्षा के लिए तत्पर रहती हैं। उसी प्रकार से मनुष्य के जीवन में अगर कष्टदायी समय आता है, उस वक्त बिना किसी विचार के, बिना विलंब अगर कोई इसकी सहायता करे तो वही सच्चा मित्र कहलाता है। कदाचित् शिवः
पार्वत्या सह नन्दनवने विहारं कुर्वन् आसीत्। विहारकरणसमये कल्पवृक्षस्य अधः आगतवन्तौ। शिवः उक्तवान् पार्वतीं, पश्यतु, एषः वृक्षः सामान्यः नास्ति। एतस्य वृक्षस्य अधः स्थित्वा भवती यत् प्रार्थयते तद् लभ्यते। पार्वती आश्चर्येण वृक्षं दृष्टवती। सा वृक्षस्य अधः स्थित्वा एवं सङ्कल्पं कृतवती, मह्यम् एकः शिशुः आवश्यकः। तदा झटिति एकः शिशुः तस्याः हस्तयोः मध्ये स्थितः। शिशुः सुन्दरः अस्ति। पार्वती अशोकसुन्दरी इति शिशोः नामकरणमपि कृतवती। अशोकसुन्दरी क्रमशः प्रवृद्धा। एतां सुन्दरीं परिणेतुं बहवः राजकुमाराः इष्टवन्तः। कश्चन हुण्डासुरः इति राक्षसः तां परिणेतुम् इष्टवान्। परन्तु पार्वत्याः सङ्कल्पः अन्यः एव। उर्वशी पुरूरवसोः पौत्राय नहुषाय स्वपुत्रीं दातुं सा इष्टवती। एतां वार्तां हुण्डासुरः ज्ञातवान्। यदा ज्ञातवान् सः नहुषं गुप्तस्थलं नीतवान्। तत्र नीत्वा पत्नीम् उक्तवान्, एतं मनुष्यं मारयित्वा अद्य मह्यं भोजनं ददातु तस्य मांसेन इति राक्षसः उक्तवान्। उक्त्वा स्नानार्थं गतवान्। राक्षसस्य पत्नी दयालुः। सा किं कृतवती, नहुषस्य समीपमागत्य, भोः नहुषा, एषः राक्षसः भयङ्करः अस्ति, माम् उक्तवान् अस्ति एतं मारयित्वा भवतः मांसेन भोजनं करोमि इति सः सङ्कल्पितवान् अस्ति। एतादृशसमये मम इच्छा नास्ति भवन्तं मारयितुं। भवान् इतः पलायनं करोतु, कथञ्चित् आत्मानं रक्षतु इति। बन्धमोक्षं कृतवती, सः पलायनं कृतवान्। नहुषः समीपस्थ वसिष्ठस्य आश्रमं गत्वा स्थितवान्। वसिष्ठः काले एकं वाक्यम् उक्तवान्, शिवपार्वत्योः सुन्दरी सुता अशोकसुन्दरी या अस्ति तां भवते दातुं पार्वती इष्टवती इति। अत्र राक्षसः हुण्डासुरः अपि तामेव कामयमानः अस्ति। सः अपि निरीक्षमाणः एव आसीत्। एतां वार्तां ज्ञात्वा नहुषः हुण्डासुरेण सह युद्धं कृतवान्। युद्धे हुण्डासुरं मारितवान्। पार्वती परमेश्वरौ स्वकन्यां नहुषाय दत्त्वा विवाहं कृतवन्तौ। अनन्तरं दम्पती सन्तोषेण जीवितवन्तौ। कथां ज्ञातवत्यः वा? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।